நாராயணீயம் 58வது தசகம் பருவகாலங்கள். त्वयि विहरणलोले बालजालै प्रलम्ब प्रमथनसविलम्बे धेनवस्वैरचाराः तृणकुतुकनिविष्टा दूरदूरं चरन्त्यः किमपि विपिनम् ऐषी काक्यम् ईशां बभूवुः। अनधिगतनिदाग क्रौर्यबृन्दावनान्तात् बहिरिदमुपयाताः काननं धेनवस्ताः तव विरहविषण्णा ऊष्मलग्रीष्मताप प्रसरविसरदम्भस्याकुला तम्बमापुः। तदनु सहसहार्यैर्दूरमन्विष्य सौरे गलितसरणिमुञ्जारण्य सञ्जातखेदं पशुकुलमभिवीक्ष्य क्षिप्रमानेतुमारात् त्वयि गतवतिः सर्वतोऽग्निर्जृम्भे सकलहरितिदीप्ते घोरबाङ्कारभीमे शिखिनि विहतमार्गा अर्धदग्धा इवार्ताः। अहह भुवनबन्धो पाहि पाहीति सर्वे शरणमुपगता स्वां तापहर्तारमेकम् अलमलमतिभीत्या सर्वतो मीलयध्वं दृशमिति तव वाचा मीलिताक्षेषु तेषु क्व नु दवदहनोऽसौ कुत्र मुञ्जाटवीसा सपति ववृतिरेते अन्तबाण्डीरदेशे। जय जय तव माया केयमीशेति तेषां नुतिभिरुदितहासो बद्धनानाविलासः। पुनरपि विपिनां ते प्राचरपाटलादि प्रसवनिकरमात्र ग्राह्यघर्मानुभावे त्वयि विमुखमिवोच्चैः तापभारं वहन्तं तव भजन वदन्तः पङ्कमुञ्चोषयन्तं तव भुजवदुदञ्च भूरि तेजप्रवाहं तपसमयमनैषीर्यामुनेषु स्थलेषु। तदनु जलदजालैः त्वद्वपुस्तुल्यभाभिः विकसदमलविद्युत् पीतवासो विलासैः सकलभुवनभाजां हर्षदां वर्षवेलां क्षितिधरकुहरेषु स्वैरवासी व्यनैषीः। कुहरतलनिविष्टं स्वां गरिष्ठं गिरीन्द्रः शिखिकुलनवकेका काकुभिस्तोत्रकारी स्फुटकुटजकदम्बस्तोमपुष्पाञ्जलिं च प्रविदधदनुभेजे देवगोवर्धनोऽसौ। अह शरदमुपेतां तां भवद्भक्तचेतो विमलसलिलपूरां मानयन् काननेषु तृणममलवनां ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यं। गुरुवायूरप्पा चरणं। सर्वत्र गोविन्दनामसङ्कीर्तनं। गोविन्द கோவிந்தா. பருவகாலங்கள் என்னும் இந்த தசகத்தில் ஸ்ரீகிருஷ்ணர் தம்முடைய பசுக்கள் மற்றும் சகாக்களுடன் அடர்ந்த காட்டுக்குள் சென்று எவ்வாறு வேணர் காலங்களில் அவர்களை காப்பாற்றியும் வசந்த காலம் மற்றும் மழை காலங்களில் அவர்களோடு ஆடிப்பாடி மகிழ்வதையும் எடுத்துரைக்கிறது.